कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरेयं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं नपदान्तद्युर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु इति सूत्रम् अस्माभिः दृष्टम्। यत्र एतेषु विधिषु परनिमित्तकः अजादेशः स्थानिवत् न भवति इति उच्यते। पदान्तविधौ स्थानिवद्भावः नास्ति, द्विर्वचनविधौ एवं सर्वत्र पदान्तद्युर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर् इति एतेषु विधिषु परनिमित्तकः अजादेशः स्थानिवत् न भवति इति उक्तम्। इदानीं बहुखट्वकः इति एकः प्रयोगः, बहुखट्वकः इति अत्र स्वरविषये दोषम् आविष्करोति। किमिति बहुखट्वकः इति एतदुदाहरणम् अचः परस्मिन् पूर्वविधौ इत्यस्मिन् सूत्रे अस्माभिः दृष्टं, पुनः स्मारयामि यत् बहुखट्वकः अत्र बह्व्यः खट्वाः यस्य इति बहुव्रीहि समासः, यत्र बह्वी खट्वा समासान्तः कप् इति एवं स्थितिः। स्त्रियाः पुंवत् इति सूत्रेण पूर्वपदस्य पुंवद्भावः भवति, पुंवद्भावे जाते बहु खट्व आ कप् आ इति आप्रत्ययः, तस्य आपः आपोऽन्यतरस्याम् इति कप्रत्यये परे आपः विकल्पेन ह्रस्वः जायते। अयम् आप् प्रत्ययः आकारः, खट्वा इत्यत्र आकारः आप् प्रत्ययः स्त्रियां विहितः, तस्य आपः विकल्पेन कपि परतः ह्रस्वः भवति इति उच्यते। इदानीं परनिमित्तकः अयम् अजादेशः ह्रस्वविधिः, अग्रे किं भवति बहुखट्व क बहुखट्वकः इति रूपं जायते। अत्र स्वरः कः इति चेत् अयं स्वरः इष्यते, यत्र हू इत्यत्र हकारोत्तरः उकारः उदात्तः स्यात्, अवशिष्टानाम् अनुदात्तता, उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः इति एवं बहुखट्वकः इत्यत्र पूर्वपदप्रकृतिस्वरः इष्यते। हू इति पूर्वपदस्य अन्तोदात्तता इष्यते। परन्तु किं प्राप्नोति, यतोहि अयं बहुशब्दः पूर्वपदे वर्तते, अतः बहोः नैवत् उत्तरपदभूम्नि इति एकं सूत्रं वर्तते। बहोर्नैवत् उत्तरपदभूम्नि इति अयं बहुशब्दः, बहोः बहुशब्दस्य यदि बहुशब्दः उत्तरपदस्य भूमां बहुत्वं वदति तदा किं भवति, नैवत्स्वरो भवति इति उच्यते। नैवत्स्वरः इति उच्यते, बहोः नैवत् स्वरो भवति। नैवत्स्वरो नाम किम् इति चेत् अत्र ह्रस्वान्ते अन्त्यात् पूर्वम् इति नैस्वरः। कोऽयं नैस्वरो नाम, यदि कप्रत्ययः परे भवति, कप्रत्यये परे ह्रस्वान्तं यद् उत्तरपदम्, अत्र ह्रस्वान्तः जातः खलु खट्वा इति आकारः ह्रस्वः, इदानीं ह्रस्वान्तः उत्तरपदं, तस्मिन् परे किं भवति अन्त्यात् पूर्वं भवति इति उच्यते। इत्युक्ते वकारः वकारोत्तरहकारः अन्त्यः, तस्मात् पूर्वः खकारे उदात्तता भवति इति उच्यते, ह्रस्वान्ते अन्त्यात् पूर्वम् इति इति कपिपरतः ह्रस्वान्तं यदुत्तरपदं तत्र अन्त्यात् पूर्वम् उदात्तं भवति इति नैवत्स्वरः प्राप्नोति। इत्युक्ते बहु अनन्तरं खट्व इत्यत्र खकारे खकारोत्तर अकारः उदात्तगुणयुक्तो भवति, एवं च बहुखट्वकः इति
अनिष्टं रूपं प्राप्नोति। यद्वारणार्थमत्र किं कृतं परनिमित्तकः अजादेशः पूर्वविधौ कर्तव्ये स्थानिवद् भवति इति उच्यते अचः परस्मिन् पूर्वविधौ इति। एवं वा परनिमित्तकः कप्रत्ययनिमित्तीकृत्य अत्र ह्रस्वः कृतः सः स्थानिवद् भवति इत्युक्ते दीर्घवद् भवति इत्यर्थः। यद्यपेयं ह्रस्वः सः दीर्घ एव भवति इति। ततः ह्रस्वान्तं यदुत्तरपदम् इति यदुच्यते तत् न लभ्यते अत्र, तन्न लभ्यते इति कारणेन अत्र खकारस्य खकारोत्तरस्य अकारस्य उदात्तः न भवति। बहुव्रीहो प्रकृत्या पूर्वपदम् इति हू इत्यस्य उकारस्य उदात्तता भवति इति इष्टं सिद्ध्यति अचः परस्मिन् पूर्वविधौ इति सूत्रस्य सञ्चारेण। परन्तु परनिमित्तकः अजादेशः स्वरविधौ स्थानिवत् न इति उच्यते। एवं वा न पदान्त दुर्वचन वरे यलोप स्वरा स्वरविधौ परनिमित्तकः अजादेशः स्वरविधौ स्थानिवत् न इति उच्यते न पदान्तसूत्रेण। तेन किं जायते परनिमित्तकः ह्रस्वविधिः। एवं वा आपोन्यतरस्यामिति ह्रस्वविधिः सः स्थानिवत् न भवति कदा स्वरविधौ कर्तव्ये पूर्वस्य स्वरविधौ कर्तव्ये किन्न भवति परनिमित्तकः अजादेशः स्थानिवत् न इति उच्यते। स्थानिवत् न इत्यस्य कः अर्थः अयं दीर्घः न ह्रस्वः एव इत्यर्थः। यदि ह्रस्व एव भवति तर्हि ह्रस्वान्ते अन्त्यात् पूर्वम् इति सूत्रम् अत्र आपतति तेन अनिष्टरूपः जायते। नपदान्तदुर्वचन वरे यलोप स्वर इति स्वरविधौ परनिमित्तकः अजादेशः स्थानिवद् भवति इति उच्यते तर्हि अत्र दोषः। परनिमित्तकः ह्रस्वादेशः अपोन्नतरस्यां पूर्वविधौ ह्रस्वान्तस्यात् पूर्वौ पूर्वम् इति कर्तव्ये स्थानिवद् भवति अचः परस्मिन् पूर्वविधौ तत्र सर्वमिष्टं सिद्ध्यति दीर्घः जायते इति। परन्तु यदि निषेधः क्रियते स्थानिवद्भावस्य नपदान्तद्रुवचन इति तदा अत्र ह्रस्वान्तता एव तिष्ठति न तु दीर्घत्वं तदा ह्रस्वान्तेऽन्त्यात् पूर्वमिति प्राप्नोति। अयमेकः दोषः स्वरविधौ स्थानिवत् न भवति इति उच्यते तर्हि दोषः। नपदान्तद्विर्वचन वरे यलोप स्वर स्वरविधो स्थानिवद्भावे स्थानिवद्भावो न भवति इति उच्यते तर्हि दोषः। अपरः दोषः परिगण्यते किर्योः। किर्योः इति कस्य शब्दस्य किं रूपं किरिशब्दस्य षष्ठी द्विवचनम् अथवा सप्तमी द्विवचनम् किरि प्लस् ओस् इति एवं स्थिते यणादेशः भवति किर् य ओस् इति जायते किरियोः इति रूपम्। एवं वा किरि ओस् यणादेशः किर्योः इति रूपम्। अत्र परनिमित्तकः अजादेशः यणादेशः। एवं वा परनिमित्तकः यणादेशः पूर्वविधौ कर्तव्ये किन्न भवति स्थानिवत् इति उच्यते परस्मिन् पूर्वविधौ इति स्थानिवद्भावः प्राप्नोति सः निषिध्यते कस्य इति चेत् दीर्घविधौ कर्तव्ये। इदानीं पश्यन्तु किमस्ति किर् य इति स्थितिः अस्ति वा एवं किर् य ओस् इति स्थितिः। एवं स्थिते अत्र हलिपरतः रेफान्तस्य उपधायाः इकारस्य दीर्घः भवति हलि च रेफवकारयोः उपधाभूतस्य इकः किं भवति दीर्घो भवति कदा हलिपरतः हलिपरतः रेफान्तस्य अथवा वकारान्तस्य च उपधायाः इकारस्य दीर्घो भवति इति हलि च इति सूत्रस्य सञ्चारः अत्र जायते। अस्माभिः किं क्रियते
अचः परस्मिन् पूर्वविधौ इति सूत्रमाश्रियते अत्र परनिमित्तकः अजादेशः यणादेशः इकारस्य स्थाने कृतः यणादेशः सः पूर्वविधौ कर्तव्ये इकारस्य दीर्घे कर्तव्ये स्थानिवत् भवति इति उच्यते। यदा स्थानिवत् भवति तदा हलिच इति सूत्रस्य कृते अयं यकाररूपेण दर्शनं न भवति अपि तु तत्र इकारस्य दर्शनं भवति। हलि हल्परकत्वाभावात् दीर्घः न भवति, क्रियोः इति स्थितिः सिद्ध्यति। परं तु नपदान्त दुर्वचन वरे यलोप स्वर सवर्ण अनुस्वार दीर्घ इति उच्यते। दीर्घविदौ परनिमित्तकः अजादेशः स्थानिवत् न इति उक्तम्। अत्र दीर्घविधिः क्रियते, परनिमित्तकः अजादेशः स्थानिवत् न इत्युक्ते यकारः यकाररूपेणैव तिष्ठति, तेन हल्परकत्वं सिद्ध्यति। हलिच इति दीर्घे कृते कीर्योः इति अनिष्टं रूपं भवति। अवगतं वा? अवगतम्। अचः परस्मिन् इति स्थानिवद्भावे प्राप्ते नपदान्तेन दीर्घविधौ स्थानिवत्वस्य निषेधः उच्यते। निषेधे कृते किं भवति? तेन दीर्घः प्राप्नोति, स्थानिवद्भावस्य निषेधः जातः। यकारः यकाररूपेणैव तिष्ठति, तस्मिन् परे हलि च इति दीर्घः प्राप्नोति इति अयमेक एकः दोषः। इष्यते च निषेधः स्थानिवद्भावस्य न सिद्ध्यति, अयमेकः दोषः किर्योः इति। बहुखट्वकः इत्यत्र स्वरविधौ दोषः, किर्योः इत्यत्र दीर्घविधौ दोषः। एवं वायोः वायुशब्दस्य षष्ठीद्विवचनम् अथवा सप्तमीद्विवचनम्, एवं वा? वायु प्लस् ओस्, अत्रापि यणादेशः भवति, उकारस्य यणादेशः जायते। यणादेशे कृते किं भवति? वायु ओस् इति स्थितिः। अत्र वायोः इति रूपं तु जायते। अत्र किं द्रष्टव्यं? वायु ओस् इति स्थिते अस्मिन् वकारे परे यकारस्य लोपः प्राप्नोति, लोपो व्योर्वलि। वकारादेशे कृते यणादेशे कृते वकारे परे यकारस्य लोपः प्राप्नोति, लोपो व्योर्वलि। परनिमित्तकः अजादेशः अयं वकारस्य स्थाने, वकारः कस्य स्थाने आगतः? उकारस्य स्थाने अजादेशः, अजादेशः अस्ति इति कारणेन परनिमित्तकः अजादेशः पूर्वविधौ यकारस्य लोपे कर्तव्ये स्थानिवद् भवति अचः परस्मिन् पूर्वविधौ, तेन उकारः दृश्यते लोपे कर्तव्ये, तेन लोपो व्योर्वलि इति न भवति अचः परस्मिन् पूर्वविधौ इति। परं तु यलोपे कर्तव्ये स्थानिवद्भावः निषिध्यते, एवं वा? नपदान्त दुर्वचन वरे यलोप, यलोपे कर्तव्ये परनिमित्तकः अजादेशः स्थानिवत् न इति उच्यते। इत्युक्ते अत्र वकारः वकाररूपेणैव तिष्ठति, इत्युक्ते वल्परकत्वं सिद्ध्यति, वलिपरे यकारस्य लोपः प्राप्नोति। किं रूपं स्यात् तर्हि? वावोः इति रूपं स्यात्। किमिष्यते? वायुवोः इति यकारस्य श्रवणमिष्यते, तेन यलोपः प्राप्नोति। इष्यते च निषेधः, स्थानिवद्भावस्य निषेधः, नाम स्थानिवद्भावः इष्यते न प्राप्नोति। अतः स्वरे दोषः, दीर्घे च दोषः, एवं यलोपे च दोषः दृष्टः, एवं वा? बहुखट्वकः इत्यत्र स्वरे दोषः दृष्टः, स्वरे दोषः। किर्योः इत्यत्र दीर्घविधौ दोषः दृष्टः, वायोः इत्यत्र यलोपे दोषः दृष्टः। नपदान्त दुर्वचन वरे यलोप स्वर सवर्णानुस्वर इति सूत्रे एतानि प्रयोजनानि अपि सन्ति, एवं दोषाः अपि सन्ति। दोषाः अपि परिगणिताः, प्रयोजनानि च परिगणितानि, उक्तानि। इदानीं किं कर्तव्यं? दोषस्य परिहारः कथम् इति चेत् उच्यते अत्र विशेषः। किं? स्वरदीर्घयलोपेषु लोपाजादेशः न स्थानिवद् भवति, अन्यत्र तु स्थानिवदेव। स्वरविधौ दीर्घविधौ यलोपविधौ कीदृशः अजादेशः स्थानिवत् न भवति? लोपरूपः अजादेशः एव।
अन्ये अजादेशाः स्थानिवत् भवन्त्येव यः लोपरूपः अजादेशः भवति स्वरविधौ कर्तव्ये सः स्थानिवत् भवति स्थानिवत् न भवति दीर्घविधौ कर्तव्ये कीदृशः अजादेशः स्थानिवत् न भवति लोपरूपः अजादेशः एव यलोपे कर्तव्ये कीदृशः स्थानिवत् न भवति लोपरूपः अजादेशः अन्ये अजादेशाः स्थानिवत् न भवन्ति क्षम्यतां स्थानिवत् भवन्त्येव अचः परस्मिन् पूर्वविधौ इति तत्र भवति एव इदानीं बहुखट्वकः इत्यत्र अजादेशः कीदृशः आसीत् ह्रस्वरूपः आपोन्यतस्यामिति ह्रस्वः जातः अजादेशः यद्यपि परं लोपरूपः नास्ति अतः तत्र स्वरविधौ कर्तव्ये स्थानिवत् न भवति इति न अत्र तु स्थानिवदेव इति उच्यते अचः परस्मिन् इत्येव सूत्रं सञ्चरति इत्युक्ते इदं निषेधसूत्रमिदस्ति न पदान्तद्विर्वचनपरे यलोपस्वरसमन्नानस्वार इति तत्र नियमनम् इदं वाक्यं येषु विधिषु ईदृशः अजादेशः नाम लोपरूपः अजादेशः स्वरे दीर्घे यलोपे च लोपरूपः अजादेशः एव न स्थानिवत् अन्ये अजादेशाः स्थानिवदेव तेन बहुखट्वकः किर्योः गिर्योः वायोः इति स्थानिवत्वात् स्वरदीर्घयलोपाः न भवन्ति अवगतं वा एवञ्च इदं तत्र परिपूर्णं भवति नाम ये दोषाः उक्ताः नपदान्त इति सूत्रस्य दोषाः ये परिगणिताः तेषां निरहरणम् एवं करोति सूत्रकारः नाम वृत्तिकारः स्वरदीर्घयलोपेषु लोपजादेशः न स्थानिवद् भवति अन्यत्र तु स्थानिवदेव इति उच्यते अवगतं वा अवगतम् यानि उदाहरणानि सन्ति स्वरस्य दीर्घस्य यलोपस्य च तत्र इदं द्रष्टव्यं किं तत्र लोपः एव क्रियते अजादेशः लोपरूपः अस्ति ये लोपरूपाः न सन्ति अजादेशाः तत्र तु स्थानिवद्भावः भवत्येव परनिमित्तकः अजादेशः स्थानिवद् भवति अतः यत्र लोपरूपः अजादेशः तत्रैव स्थानिवद्भावस्य निषेधः नपदान्तसूत्रं गच्छति अवगतं वा एतेन इदं सूत्रं परिसमाप्तं नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति तत्र स्वरे स्वर अन्यत् दीर्घ अन्यत् यलोप येषु विधिषु अजादेशः कीदृशः स्यात् लोपरूपः स्यात् तत्रैव स्थानिवद्भावस्य निषेधः अन्यत्र तु स्थानिवद्भावः भवति अवगतं वा परिसमाप्तमिदं सूत्रम् तस्मिन् दिने एतत् सर्वं सिद्धं नासीत् अतः पुनः आहूतं मया अस्तु ओहो इदानीमागताः स्वरदीर्घयलोपेषु लोपजादेशः न स्थानिवत् अन्यत्र तु स्थानिवदेव इति अस्तु वा प्रष्टव्यं किमपि प्रश्नाः सन्ति वा हरि ओम् अस्मिन्नेव वर्गे यत् पठितं तदेव प्रष्टव्यमिति न अन्यत् किमपि स्थानिवद्भावे प्रष्टव्यं किमपि अस्ति चेत् तर्हि पृच्छता स्थानिवत्प्रकरणं स्थानिवदादेशः नल्विधौ इतः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरे यलोपस्वरसवर्णानुस्वर इति एतत् सूत्रत्रयम् अधिकृत्य यदि प्रश्नाः सन्ति तर्हि